गर्भमाधेहि यः पुमान् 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 आदित्ये चन्द्रवर्णानाम् गर्भमाधेहि यः पुमान् आदित्ये चन्द्रवर्णानाम् गर्भमाधेहि यः पुमान् आदित्ये चन्द्रवर्णानाम् गर्भमाधेहि यः पुमान् आतनुष्व प्रतनुष्व उद्धमाधमसन्धम आदित्ये चन्द्रवर्णानाम् गर्भमाधेहि यः पुमान् इतः सिक्तगुं सूर्यगतम् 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 चन्द्रमसि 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 रसङ्कृधि चन्द्रमसि रसङ्कृधि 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 चन्द्रमसि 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 रसङ्कृधि इतः सिक्तगुं सूर्यगतम् चन्द्रमसि रसङ्कृधि इतः सिक्तगुं सूर्यगतम् चन्द्रमसि रसङ्कृधि इतः सिक्तगुं सूर्यगतम् चन्द्रमसि रसङ्कृधि वारादन् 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 जनया वारादन् जनया वारादन् जनया वारादन् जनया वारादन् जनया वारादन् जनया ग्रेग्निम् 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 जनया ग्रेग्निम् जनया ग्रेग्निम् जनया ग्रेग्निम् जनया ग्रेग्निम् वारादन्यनया ग्रेग्निम् वारादन् जनया ग्रेग्निम् वारादन् जनया ग्रेग्निम् वारादन् जनया ग्रेग्निम् वारादन्यनया ग्रेग्निम् वारादन् जनया ग्रेग्निम् वारादन्यनया ग्रेग्निम् वारादन् जनया ग्रेग्निम् वारादन् जनया ग्रेग्निम् वारादन् जनया
वारादन्जनयाग्रेग्निम् य एको रुद्र उच्यते वारादन्जनयाग्रेग्निम् य एको रुद्र उच्यते इतस्सिक्तकुं सूर्यगतम् चन्द्रमसेरसङ्गृधि वारादन्जनयाग्रेग्निम् य एको रुद्र उच्यते असङ्ख्यातासहस्राणि स्मर्यते न च दृश्यते
स्मर्यते न च दृश्यते स्मर्यते न च दृश्यते स्मर्यते न च दृश्यते स्मर्यते न च दृश्यते स्मर्यते न च दृश्यते स्मर्यते न च दृश्यते असंख्याता सहस्राणि स्मर्यते न च दृश्यते असंख्याता सहस्राणि स्मर्यते न च दृश्यते असंख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत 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 आमन्द्रै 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 आमन्द्रैरिन्द्र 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 हरिभिः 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 एवमेतन्निबोधत आमन्द्रैरिन्द्र हरिभिः एवमेतन्निबोधत आमन्द्रैरिन्द्र हरिभिः एवमेतन्निबोधत आमन्द्रैरिन्द्र हरिभिः असंख्याता सहस्राणि स्मर्यते न च दृश्यते एवमेतन्निबोधत आमन्द्रैरिन्द्र हरिभिः आतनुष्व प्रतनुष्व उद्दमाधम सन्दमा आदित्ये चन्द्रवर्णानां गर्भमादेहि यः पुमान इतः सिक्त
సిక్తగుం సూర్యగతం చంద్రమసేర సంకృతి వారాదం జనయాగ్రేగ్నిం య ఏకో రుద్ర ఉచ్యతే అసంఖ్యాతా సహస్రాణి స్మర్యతేన చ దృశ్యతే ఏవమేతన్ నిబోధత ఆమంద్రైరింద్ర హరిభిః ఆతనుష్వ ప్రతనుష్వ ఉద్ధమాధమ సంధమ ఆదిత్యే చంద్రవర్ణానాం గర్భమాధే ఇయః పుమాన ఇతః సిక్తగుం సూర్యగతం చంద్రమసేర సంగ్రిధి వారాదం జనయాగ్రేగ్నిం య ఏకో రుద్ర ఉచ్యతే అసంఖ్యాతా సహస్రాణి స్మర్యతేన చ దృశ్యతే ఏవమేతన్నిబోధత ఆమంద్రైరింద్ర హరిభిః ఆతనుష్వ ప్రతనుష్వ ఉద్ధమాధమ సంధమ ఆదిత్యే చంద్రవర్ణానా గర్భమాధేయః పుమాన ఇతః సిక్తగుం సూర్యగతం చంద్రమసేర సంగ్రిధి వారాదం జనయాగ్రేగ్నిం య ఏకో రుద్ర ఉచ్యతే అసంఖ్యాతా సహస్రాణి స్మర్యతేన చ దృశ్యతే ఏవమేతన్నిబోధత ఆమంద్రైరింద్ర హరిభిః ఓం శాంతి శాంతి శాంతిః.